नमस्सर्वेभ्यः सुस्सायं च। अद्य साहित्ये काव्यभेदान् पठामः। काव्यं द्विविधं भवति, दृश्यश्रव्यभेदेन। दृश्यकाव्यम् अभिनेयम्, अभिनेतुं योग्यम् अभिनेयं स्वरूपारोपवत् रूपकमपि कथ्यते। अभिनयञ्च अवस्थानुकरणं। स च अभिनयः आङ्गिक वाचिक आहार्य सात्विकभेदैः चतुर्विधः। दृश्यकाव्यस्य रूपकस्य दशभेदाः सन्ति। नाटकमथप्रकरणं बाणव्यायोगसमवकारडिमाः ईहामृगाङ्गवीथ्यः प्रहसनमिति रूपकाणि दश। श्रव्यकाव्यं तु श्रोत्ररूपं द्विविधं, गद्यं पद्यं चेति। यथोक्तं श्रव्यश्रोतव्यमात्रं तत्पद्यगद्यमयं द्विधा। छन्दोबद्धं पद्यं तेन मुक्तं मुक्तकम्। गद्यपद्यमयं चम्पूकाव्यं द्वाभ्यां तु युग्मकं सदान्तिकं त्रिभिरिष्यते। अनन्तरं काव्यं मुख्यतया त्रिप्रकारेण विभज्यते। उत्तमकाव्यं, मध्यमकाव्यम्, अधमकाव्यं चेति। काव्यप्रकाशे सर्वम् एवमस्ति विभागः। तत्र उत्तमकाव्यं किमिति पठामः। उत्तमकाव्यस्य लक्षणं प्रतिपादितमित्थं मम्मटाचार्येण काव्यप्रकाशे यत् इदमुत्तममतिशयेन व्यङ्ग्ये वाच्या ध्वनिर्बुधैः कथितः। तर्हि उत्तमकाव्यं ध्वनिकाव्यमेव भवति। काव्यस्य भेदाः गुणीभूतव्यङ्ग्यचित्रत्वेन च कृताः। तत्र लक्षणे अस्मिन् इदं पदं काव्यबोधकं। यत्र काव्ये वाच्यार्थापेक्षया व्यङ्ग्यार्थेन चमत्कृतिरुत्पद्यते, अतः ध्वन्यते व्यङ्ग्यार्थः शब्दं विना यस्मिन् काव्ये इति ध्वनिकाव्यम्। साहित्यदर्पणे एवमुच्यते। वाच्यातिशयिनि व्यङ्ग्ये ध्वनिस्तत् काव्यम् उत्तमम्। अर्थात् वाच्यादतिशयिनि सति ध्वन्यते अर्थः यस्मिन् इति ध्वनिर्नाम उत्तमं काव्यम्। वैयाकरणैस्तु प्रधानभूतस्फोटरूपव्यङ्ग्यव्यञ्जकस्य शब्दस्य ध्वनिरिति व्यवहारः कृतः। तन्मतानुसारेणैव साहित्याचार्यैरपि व्यङ्ग्यार्थाभिव्यक्तौ ध्वनिरिति व्यवह्रियते। एषा ध्वनिः लक्षणाभिधा मूला द्विविधा। उत्तमकाव्यस्य उदाहरणं यथा निःशेषच्युतचन्दनं स्तनतडं निर्मृष्टरागोधरो नेत्रे दूरमनञ्जने पुलकिता तन्वी तवेयं तनुः। मिथ्यावादिनि दूतिबान्धवजनस्य ज्ञातपीठागमे वापि स्नातुमितो गतासि न पुनस्तस्याधमस्यान्तिकम्। अत्र तदन्तिकमेव रन्तुं गतासीति प्राधान्येन अधमपदेन व्यज्यते। जगन्नाथस्य पण्डितराजजगन्नाथस्य रसगङ्गाधरे काव्यचतुष्टयस्य विषये वदति।
उत्तमोत्तमकाव्यम् उत्तमकाव्यं मध्यमकाव्यम् अधमकाव्यं चेति तत्र उत्तमोत्तमरूपेण लक्षणं कृतं शब्दार्थौ यत्र गुणीभावितात्मानौ कमप्यर्थमभिव्यक्तः तदाद्यम् उत्तमं तु यत्र व्यङ्ग्यप्रधानमेव सच्चमत्कारकारणं तद्वितयम् मध्यमकाव्यलक्षणं मध्यमकाव्यस्य लक्षणं मम्मटाचार्येण उक्तं लक्षणं काव्यप्रकाशे अतादृशी गुणीभूत व्यङ्ग्यं तु मध्यमम् अतादृशी गुणीभूतमव्यङ्ग्यं तु मध्यमम् इति अर्थात् यत्र काव्ये वाच्यापेक्षया व्यङ्ग्यार्थः अतिशयेन चमत्कृतो न भवति तदेव मध्यमकाव्यं गुणीभूतव्यङ्ग्यकाव्यमपि कथ्यते। तदनन्तरं साहित्यदर्पणे मध्यमकाव्यस्य लक्षणमस्ति अपरं तु गुणीभूतव्यङ्ग्यं वाच्यादनुत्तमे व्यङ्ग्ये अतः व्यञ्जनया प्रतिपाद्ये अर्थे अभिधा प्रतिपाद्यात् अनुत्कृष्टे सति गुणीभूतव्यङ्ग्यं काव्यं भवति। उदाहरणं यथा ग्रामतरुणं तरुण्या नवमञ्जुलमञ्जरीसनाथकं पश्यन्त्या भवति दुर्मृत्युनितरां मलिना मुखच्छाया। अत्र वञ्जुललतागृहे दत्तसङ्केता न आगता इति व्यङ्ग्यार्थापेक्षया वाच्यस्यैव चमत्कृतिं गुणीभूतव्यङ्ग्यं नाम मध्यमकाव्यं। तत्र जगन्नाथस्य लक्षणमस्ति यत्र व्यङ्ग्यचमत्कार असमानाधिकरणो वाच्यचमत्कारः तृतीयम् अयं सरसनोत्कर्षे पीनस्तनविमर्दनः नाभ्यूरुजघनस्पर्शी नीवी विस्रंसनःकरः इत्युदाहरणं काव्यप्रकाशे। अधमकाव्यलक्षणं भवति मम्मटाचार्येण काव्यप्रकाशे एवं वदति शब्दचित्रं वाच्यचित्रम् अव्यङ्ग्यं त्ववरं स्मृतम् अर्थात् व्यङ्ग्यरहितकाव्यम् अधमम् अव्यङ्ग्यम् इति स्फुटप्रतीयमानार्थरहितम्। काव्यमिदं चित्रकाव्यमपि उच्यते। तच्चित्रं द्विविधं शब्दचित्रं वाच्यचित्रं चेति। चित्रपदस्य अर्थः गुणालङ्कारयुक्तम्। शब्दचित्रोदाहरणं यथा स्वच्छन्दोच्छलदच्छकच्छकुहरत् मन्दाकिनी मन्दताम्। उदाहरणे व्यङ्ग्यार्थाभावात् अनुप्रासजन्य एव चमत्कृतिवशात् शब्दचित्रम्। एवं काव्यस्य भेदाः अपि प्रोक्ताः। धन्यवादः।